ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच। सुखं स्वपुर्यां निवसन् द्वारकायां श्रियः पतिः सर्वसम्पत्समृद्धायां जुष्टायां वृष्णिपुङ्गवैः स्त्रीभिश्चोत्तमवेषाभिर्नवयौवनकान्तिभिः कन्दुकादिभिर्हर्म्येषु क्रीडन्तेभिस्तडिद्युभिः नित्यं सङ्कुलमार्गायां मदच्युद्भिर्मतङ्गजैः स्वलङ्कृतैर्भटैरश्वैरथैश्च कनकोज्ज्वलैः उद्यानोपवनाढ्यायां पुष्पितद्रुमराजिषु निर्विशद्भृङ्गविहगैर्नादितायां समन्ततः रेमे षोडशसाहस्रपत्नीनामेकवल्लभः तावद्विचित्ररूपोऽसौ तद्गृहेषु महर्धिषु प्रोत्फुल्लोत्पलकल्हारकुमुदां भोजरेणुभिः वासितामलतोजेषु कूजद्विजकुलेषु च विजहारविगाह्याम्भोः हृदिनीषु महोदयः कुचकुङ्कुमलिप्ताङ्गः परिरब्धश्च जोषिताम् उपगीयमानो गन्धर्वैर्मृदङ्गपणवानकान् वादयद्भिर्मुदा वीणां सूतमागधवन्दिभिः सिच्यमानोच्युतस्ताभिर्हसन्तीभिः स्मरेचकैः प्रतिषिञ्चन् विचिक्रीडे यक्षेभिर्यक्षराणिव ताः क्लिन्नवस्त्रविवृतोरुकुचप्रदेशाः सिञ्चन्त्यबुद्धृतबृहत्कवरप्रसूनाः कान्तं स्मरेचकजिहीरशयोपगुह्य जातस्मरोत्सवलसद्वदनाविरेजुः कृष्णस्तु तत्स्तनविषज्जितकुङ्कुमस्रक्रीडाभिषङ्गधुतकुन्तलवृन्दबन्धः सिञ्चन्मुहुर्युवतिभिः प्रतिषिच्यमानो रेमे करेणुभिर्वेभपतिः परीतः नटानां नर्तकीनां च गीतवाद्योपजीविनां क्रीडालङ्कारवासांसि कृष्णोदात्तस्य च स्त्रियः कृष्णस्यैवं विहरतो गत्यालापेक्षितस्मितैः नर्मक्ष्वेलिपरिष्वङ्गैः स्त्रीणां किल हृताधियः ऊचुर्मुकुन्दैकधियो गिरमुन्मत्तवज्जडम् चिन्तयन्त्योरविन्दाक्षं तानि मे गदतः शृणु महिष्यवूचुः कुररिविलपसि त्वं वीतनिद्रानशेषे स्वपिति जगति रात्र्यामीश्वरो गुप्तबोधः वयमिव सखि कच्चिद्गाढनिर्भिन्नचेता नलिननयनहासोदारलीलेक्षितेन नेत्रे निमीलयसि नक्तमदृष्टबन्धुस्त्वं रोरवीषि करुणं वद चक्रवाकि दास्यं गता वयमिवाच्युतपादजुष्टां किं वा स्रजं स्पृहयसे कबरेण वोढुम् भो भोः सदा निष्टनसे उदन्नलब्धनिद्रोऽधिगतप्रजागरः किं वा मुकुन्दापहृतात्मलाञ्छनप्राप्तां दशां त्वं च गतो दुरत्ययाम् त्वयि यक्ष्मणा बलवतासि गृहीत इन्दो क्षीणस्तमो न निजदीधितिभिः क्षिणोषि कच्चिन्मुकुन्दगदितानि यथा वयं त्वं विस्मृत्य भो स्थगितगीरुपलक्ष्यसेनः किं त्वाचरितमस्माभिर्मलया निलते प्रियं गोविन्दापाङ्गनिर्भिन्ने हृदि रजसि न स्मरन् मेघश्रीमंस्त्वमसि दजितो यादवेन्द्रस्य नूनं श्रीवत्साङ्कं वयमिव भवान् ध्यायति प्रेमबद्धः अत्युत्कण्ठस्य बलहृदयोऽस्मद्विधो बाष्पधाराः स्मृत्वा स्मृत्वा विसृजसि मुहुर्दुःखदस्तत्प्रसङ्गः प्रियरावपदानि भाषसे मृतसञ्जीविकयानया गिरा करवाणि किमद्यते प्रियं वद मे वल्गितकण्ठको किल न चलसि न वदस्युदारबुद्धे क्षितिधर चिन्तयसे महान्तमर्थम् अपिबत वसुदेवनन्दनाङ्घ्रिं वयमिव कामयसे स्तनैर्विधर्तुम्
शुष्यध्रदाः कर्षिता बत सिन्धुपत्न्यः सम्प्रत्यवास्तकमलश्रियैष्टभर्तुः यद्वद्वयं मधुपतेः प्रणयावलोकमप्राप्य मुष्टहृदयाः पुरुकर्षिता स्म हंसस्वागतमास्यतां पिबवयो ब्रोह्यङ्गशौरेः कथां दूतं त्वान्नुविदाम कच्चिदजितस्वस्त्यास्तवुक्तं पुरा किं वा नश्चलसौहृदस्मरति तं कस्माद्भजामो वयं क्षौद्रालापय कामदं श्रियमृते सैवैकनिष्ठा स्त्रियाम् इतीदृशेन भावेन कृष्णे योगेश्वरेश्वरे क्रियमाणेन माधव्यो लेभिरे परमां गतिम् श्रुतमात्रोऽपि यस्त्रीणां प्रसह्याकर्षते मनः उरुगायोरुगीतो वा पश्यन्तीनां कुतः पुनः याः सम्पर्यचरन् प्रेम्णा पादसंवाहनादिभिः जगद्गुरुं भर्तृबुद्ध्या तासां किं वर्ण्यते तपः एवं वेदोदितं धर्ममनुतिष्ठन् सतां गतिः गृहं धर्मार्थकामानां मुहुश्चादर्शयत्पदम् आस्थितस्य परं धर्मं कृष्णस्य गृहमेधिनाम् आसन् 16,000 महिष्यश्च शताधिकम् तासां स्त्रीरत्नभूतानामष्टौ याः प्रागुदाहृताः रुक्मिणी प्रमुखा राजंस्तत्पुत्राश्चानुपूर्वशः एकैकस्यां 10 कृष्णो जीजनदात्मजान् यावत्यात्मनो भार्या अमोघगतिरीश्वरः तेषामुद्दामवीर्याणामष्टादश महारथाः आसन्नुदारयशसस्तेषां नामानि मे शृणु प्रद्युम्नश्चानिरुद्धश्च दीप्तिमान् भानुरेव च साम्बो मधुर्बृहद्भानुश्चित्रभानुर्वृकोरुणः पुष्करो वेदबाहुश्च श्रुतदेवः सुनन्दनः चित्रबाहुर्विरूपश्च कविर्न्यग्रोधयेव च एतेषामपि राजेन्द्रतनुजानां मधुद्विषः प्रद्युम्नासीत् प्रथमः पितृवद्रुक्मिणीसुतः स रुक्मिणो दुहितरमुपजेमे महारथः तस्मात् सुतो निरुद्धो भून्नागायुतबलान्वितः स चापि रुक्मिणः पौत्रीं दौहित्रो जगृहे ततः वज्रस्तस्याभवद्यस्तु मौसलादवशेषितः प्रतिबाहुरभूत्तस्मात् सुबाहुस्तस्य चात्मजः सुबाहोः शान्तसेनोऽभूच्छतसेनस्तु तत्सुतः न ह्येतस्मिन् कुले जाता अधना अबहुप्रजाः अल्पायुषोऽल्पवीर्याश्च अब्रह्मण्याश्च जज्ञिरे यदुवंशप्रसूतानां पुंसां विख्यातकर्मणां संख्या न शक्यते कर्तुमपि वर्षायुतैर्नृप 3,00,000,000 च आसन् यदुकुलाचार्याः कुमाराणामिति श्रुतम् संख्यानं यादवानां कः करिष्यति महात्मनां यत्रायुतानामयुतलक्षेणास्ते स आहुकः देवासुराः वहता दैतेया ये सुदारुणाः ते चोत्पन्ना मनुष्येषु प्रजादृप्ता बबाधिरे तन्निग्रहाय हरिणा प्रोक्ता देवाय दोः कुले अवतीर्णाः कुलशतं तेषामेकाधिकं नृप तेषां प्रमाणं भगवान् प्रभुत्वेनाभवद्धरिः ये चानुवर्तिनस्तस्य ववृधुः सर्वयादवाः शय्यासनाटनालापक्रीडास्नानादिकर्मसु न विदुः सन्तमात्मानं वृष्णयः कृष्णचेतसः तीर्थं चक्रे नृपो नय्यदजनि यदुषु स्वस्सरित्पादशौचं विद्विट्स्निग्धास्वरूपं ययुरजितपरा श्रीर्यदर्थेऽन्ययत्नः यन्नामामङ्गलघ्नं श्रुतमथ गदितं यत्कृतो गोत्रधर्मः कृष्णस्यैतन्न चित्रं क्षितिभरहरणं कालचक्रायुधस्य
जयति जननिवासो देवकी जन्मबाधो यदुवरपरिषत्स्वैर्दोर्भिरस्यन्न धर्मम् स्थिरचरवृजिनग्नः सुस्मितश्रीमुखेन व्रजपुरवनितानां वर्धयन् कामधेवम् इत्थं परस्य निजवर्त्मरिरक्षयात्तलीलातनोस्तदनुरूपविडम्बनानि कर्माणि कर्मकषणानि यदूत्तमस्य श्रूयादमुष्य पदयोरनुवृत्तिमिच्छन् मर्त्यस्तयानुसवमेधितया मुकुन्दः श्रीमत्कथाश्रवणकीर्तनचिन्तयैति तद्धाम दुस्तरकृतान्तजवापवर्गं ग्रामाद्वनं क्षितिभुजोऽपि ययुर्यदर्थाः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रीकृष्णचरितानुवर्णनं नाम 90तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।